ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुज्यमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य 67तमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। अस्मिन् पाठे षडुत्तरद्विशततमात् धातोः आरभ्य षोडशोत्तरद्विशततमं धातुं यावत् अस्माभिः धातूनां रूपाणां वाचनं कृतं। तत्र लछलाछि लक्षणे, वाछि इच्छायाम्, आछि आयामे, ह्रीच्छ लज्जायां, हुर्च्छा कौटिल्ये, मूर्च्छा मोहसमुच्छ्राययोः, स्फूर्च्छा विस्तृतौ, युच्छ प्रमादे, उछि उञ्छे, उच्छी निवासे विवासे निवासे इति न विवासे इति एते धातवः पठिताः। एतेषां रूपाणि पठितानि। अत्र मध्ये मध्ये सैद्धान्तिकी चर्चा अपि कृता। यथा हुर्च्छा इत्यत्र उपधायाञ्च इत्यनेन दीर्घः, तद्वत् स्फूर्च्छा इत्यत्रापि सः दीर्घः भवति। उछि इत्यत्र नुमागमः इदित्वात् भवति इति। सम्यक्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। उछि उञ्छ इति अयमप्युदुपधः उञ्छति इति इदित्वान्नुमे अलघूपधत्वान्न गुणः उञ्छाञ्चकारेति नुमि कृते संयोगे गुरु इत्युकारस्य गुरुत्वात् इजादेश्च इत्याम् इति भावः। सम्यक्। इति तत्र अस्माभिः दृष्टम्। अधुना अस्माकं क्रमे भ्वादिप्रकरणस्यास्य 67तमः पाठः आरब्धो भवति। 67तमे पाठे अस्मिन् आदौ तावत् वयं यं धातुं पठामः सः भवति धृज इति। तत्र 17तमः धातुः एषः भवति। अत्र क्रमशः केचन गत्यर्थकाः धातवः वर्तन्ते। कथयति धृजधृजी, ध्रजध्रजी, ध्वजध्वजी गतौ, एते गत्यर्थकाः वर्तन्ते। सर्वेषामपि एकमेकं रूपं मूले प्रदत्तं वर्तते। धर्जति, धृञ्जति, ध्रजति, ध्रञ्जति, ध्वजति, ध्वञ्जति, एवं रीत्या। व्याख्याता किं कथयति अत्र तत् पश्यामः। आद्यौ रुदुपधौ, नाम आद्यौ द्वौ एतेषु गत्यर्थकेषु यौ वर्तेते। कौतौ धृज धृजी इति। रुदुपधौ नाम ऋकारः उपधावर्णः वर्तते अनयोः। इतरे चत्वारः अदुपधाः, नाम अन्ये ये चत्वारः वर्तन्ते ध्रज ध्रजि ध्वज ध्वजिते अदुपधाः वर्तन्ते। ततः उक्तं द्वितीयचतुर्थषष्ठा इदितः, नाम एते इदितः वर्तन्ते। द्वितीयः कः? धृजि। चतुर्थः कः? ध्रजि। षष्ठः कः? ध्वजि। एते इदितः वर्तन्ते। सम्यक्। आम्, तर्हि अत्र अग्रे कथयति धर्जति इत्यत्र कथयति व्याख्याता शपि लघुपदगुणः रपरत्वं, नाम लटितपि शपि लघुपदगुणः भवति, रपरत्वम्, अतः रूपं सिद्धं भवति धर्जति इति। गत्यर्थकः एव अयमपि धातुः, अतः गतिविशेषः एव अत्रापि ज्ञातो भवति। सम्यक्। अतः आम्, तर्हि लटि अत्र कथं रूपाणि चेत् धर्जति धर्जतः धर्जन्ति, धर्जसि धर्जत्थः धर्जथ, धर्जामि धर्जावः धर्जामः,
व्याख्याता अग्रे कथयति दधर्ज आम् दधर्ज दधृजतुः इति कथयति, नाम लिटः रूपद्वयं कथयति। तर्हि तदेव धृज धृज धृधृज उरुत् धर्धृज हलादिशेषः धधृज अभ्यासे चर्चा दधृज दधृज इत्यवस्थायां गुणः लघुपदगुणः ध अर्ज दधर्ज इति भवति। द्विवचने बहुवचने तु गुणः न भवति। असंयोगात् लिट्कित् इति कित्वा तयोः नाम द्विवचने बहुवचने च कित्वेन गुणनिषेधः सत्वात्, अतः द्विवचने दधृजतुः बहुवचने दधृजुः इत्येवं रूपम्। मध्यमपुरुषे दधर्जिथ अत्रापि गुणः भविष्यति। दधृजथुः दधृज उत्तमपुरुषे दधर्ज दधृजीवः नैव दधृजीव दधृजिम पुनः वदामि दधृजिव दधृजिम एवं रीत्या रूपाणि भवन्ति। सम्यक्। ततः अग्रे लुट् भवति। धर्जिता धर्जितारो धर्जितारः धर्जितासि धर्जितास्थः धर्जितास्थः धर्जितास्मि धर्जितास्वः धर्जितास्मः। तदनन्तरं लृट् भवति। धर्जिष्यति धर्जिष्यतः धर्जिष्यन्ति धर्जिष्यसि धर्जिष्यथः धर्जिष्यथः धर्जिष्यामि धर्जिष्यावः धर्जिष्यामः। तदनन्तरं लोट् भवति। धर्जतु धर्जतात् धर्जतां धर्जन्तु धर्ज धर्जतात् धर्जतं धर्जत धर्जानि धर्जाव धर्जामः। तदनन्तरं लिङ् भवति, नैव लङ् भवति। अधर्जत् अधर्जताम् अधर्जन् अधर्जः अधर्जतम् अधर्जत अधर्जम् अधर्जाव अधर्जाम। तदनन्तरं लिङ् भवति। धर्जेत् धर्जेतां धर्जेयुः धर्जेः धर्जेतं धर्जेत धर्जेयं धर्जेव धर्जेम। तदनन्तरम् आशीर्लिङ् भवति। आशीर्लिङ्गः एकं रूपं व्याख्यात्रापि प्रदत्तं वर्तते। धृज्यात् लुङः अपि एकं रूपं दत्तमस्ति। अधर्जीत् धृज्यात् इत्यत्र यासुटः कित्वं भवति, अतः गुणः न भवति इत्येव विशेषः। अतः धृज्यात् धृज्यास्तां धृज्यासुः धृज्याः धृज्यास्तं धृज्यास्तधृज्या संधृज्या स्वधृज्या स्म। ततः अधर्जीत् इत्यस्ति खलु। आम् व्याख्यात्र उक्तम् अधर्जीत् खलु, तदेव गुणः भविष्यति। आम् अतः अतो हलादेर्लघोः इति न प्रवर्तते, यतोहि रेफजकारयुक्तः संयोगः परतः वर्तते। अतः वृद्धिः अत्र भवति। वदव्रजहलन्तस्याचः इति किं कथयति तद्द्रष्टव्यम्। यद्यपि पठितं तदेव वदव्रजहलन्त हलन्तः तु एषः धातुः अस्ति एव, परन्तु तत्र अकारस्य एव दीर्घः उच्यते खलु। व्रजेः वदेः व्रजेः हलन्तस्य च अङ्गस्य अचः स्थाने वृद्धिः स्यात् सिचि परस्मैपदेषु, तर्हि तु वृद्धिः स्यात् खलु। वृद्धिः स्यात् यदि, तर्हि अधर्जीत् इति कथम् अधार्जीत् इति वक्तव्यं खलु, यतोहि अङ्गम् अस्ति, अङ्गे अकारः अत्र लब्धः वर्तते वा न वा। तत्र वदव्रजहलन्तस्य आचः इति सप्तमाध्यायस्य द्वितीयपादस्य तृतीयस्य अयं विषयः वर्तते। सप्तमाध्याये नाम सपादसप्ताध्यायीरेव वर्तते। अपि च पुगन्तलघुपदस्य च इति क्व एषापि सपादसप्ताध्यायी एव वर्तते। अतः असिद्धत्वविचारोऽपि न वर्तते। अतः अत्र वृद्धिः स्यात् इति चिन्त्यते। एवं खलु। तर्हि वृद्धौ अधार्जीत् इति युक्तं स्यात् इति भाति। अन्यः निषेधः तु सद्यः मया न स्फुर्यते अत्र। यत् अतो हलादेर्लघु इति विकल्पोऽपि नास्ति, यतोहि लघु नास्ति अयम् आकारः। अतः अधार्जीत् अधार्जिष्टाम् अधार्जिषुः अधार्जीः अधार्जिष्टम् अधार्जिष्ट अधार्जिषम्
लृङि तावत् अधर्जिष्यत् अधर्जिष्यताम् अधर्जिष्यन् अधर्जिष्यः अधर्जिष्यतम् अधर्जिष्यत अधर्जिष्यम् अधर्जिष्याव अधर्जिष्याम। सम्यक्। तदनन्तरम् अग्रे धातुः वर्तते मूले धृजि इदित् अस्ति, अत्र नुम् भविष्यति। सम्यक्। नुमः कारणात् उपधायाम् उकारः उपधाभूतः उकारः न लभ्यते इति कृत्वा अत्र नाम उपधागुणः अपि न भवति, अतः धृञ्जति। व्याख्याता कथयति इदित्वान्नुं भवति दद्धृञ्ज, सः तु लिटः रूपं कथयन्नस्ति। वयं लटः आदौ वदामः। धृञ्जति धृञ्जतः धृञ्जन्ति धृञ्जसि धृञ्जथः धृञ्जथः धृञ्जामि धृञ्जावः धृञ्जामः। सम्यक्। तदनन्तरं तत्र व्याख्याता लिटः रूपं कथयन्नस्ति दद्धृञ्ज। कथं रूपाणि? दद्धृञ्ज दद्धृञ्जतुः दद्धृञ्जुः दद्धृञ्जिथ दद्धृञ्जथुः दद्धृञ्ज दद्धृञ्ज दद्धृञ्जिव दद्धृञ्जिम। सम्यक्। अग्रे कथयति अग्रे तु लिटि लिङि आशीर्लिङि कथयन्नस्ति व्याख्याता। ततः प्राक्तनान् लकारान् वयम् आदौ वदामः। लुट् अग्रे भवति। धृञ्जिता धृञ्जितारो धृञ्जितारः धृञ्जितासि धृञ्जितास्थः धृञ्जितास्थ धृञ्जितास्मि धृञ्जितास्वः धृञ्जितास्मः। लृट् धृञ्जिष्यति धृञ्जिष्यतः धृञ्जिष्यन्ति धृञ्जिष्यसि धृञ्जिष्यथः धृञ्जिष्यथ धृञ्जिष्यामि धृञ्जिष्यावः धृञ्जिष्यामः। लोट् धृञ्जतु धृञ्जतात् धृञ्जतां धृञ्जन्तु धृञ्ज धृञ्जतात् धृञ्जतं धृञ्जत धृञ्जानि धृञ्जाव धृञ्जाम। लङ् अधृञ्जत् अधृञ्जताम् अधृञ्जन् अधृञ्जतः अधृञ्जः अधृञ्जतम् अधृञ्जत अधृञ्जम् अधृञ्जाव अधृञ्जाम। लिङ् धृञ्जेत् धृञ्जेतां धृञ्जेयुः धृञ्जेः धृञ्जेतं धृञ्जेत धृञ्जेयं धृञ्जेव धृञ्जेम। तदनन्तरं अग्रे भवति आशीर्लिङ्। तत्र कथयति व्याख्याता इदित्वान्न लोपो न एवं अनिदितामिति न प्रवर्तते इति। धृञ्जात् धृञ्जास्तां धृञ्जासुः धृञ्जाः धृञ्जास्तं धृञ्जास्तधृञ्जासं धृञ्जास्वधृञ्जास्म। तदनन्तरं लुङ् अधृञ्जीत् इत्यस्ति, एवं खलु। अधृञ्जीत् अधृञ्जिष्टाम् अधृञ्जिषुः अधृञ्जीः अधृञ्जिष्टम् अधृञ्जिष्टम् अधृञ्जिष्टा अधृञ्जिषम् अधृञ्जिष्व अधृञ्जिष्म। सम्यक्। तदनन्तरं लृङ् लकारः अस्ति। अधृञ्जिष्यत् अधृञ्जिष्यताम् अधृञ्जिष्यन् अधृञ्जिष्यः अधृञ्जिष्यतम् अधृञ्जिष्यत अधृञ्जिष्यम् अधृञ्जिष्याव अधृञ्जिष्याम। एवं रूपाणि भवन्ति। सम्यक्। तदनन्तरम् अग्रे अस्ति ध्रज इति, एवं खलु। अतः मूले ध्रज इति अस्ति खलु, तत्र व्याख्याता कथयति ध्रजति इति। सः अग्रे लिडादिषु कथयन्नस्ति। लटः आदौ रूपाणि वदामः। ध्रजति ध्रजतः ध्रजन्ति ध्रजसि ध्रजथः ध्रजथः ध्रजामि ध्रजावः ध्रजामः। एवं खलु। कथयति लिटि णलि दध्राज नाम ध्रज ध्रज धध्रज दध्रज अत उपधायाः दध्रा दध्राज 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 दध्रजतुः दध्रजुः दध्रजिथ। अत्र नाम णलि परतः एव उपधः दीर्घः इति स्मर्तव्यम्। णलुत्तमो वा इति चापि स्मर्तव्यम्। दध्रजिथ दध्रजिथ दध्रजथुः दध्रज अत्रापि वृद्धिः न दध्रज उत्तमपुरुषे दध्राज दध्रज रूपद्वयं। दध्रजिव दध्रजिम एवं। सम्यक्। अग्रे तत्र लुट् ध्रजिता ध्रजितारौ ध्रजितारः ध्रजितासि ध्रजितास्थ ध्रजितास्थ ध्रजितास्मि ध्रजितास्वः ध्रजितास्मः। सम्यक्। तदनन्तरं अग्रे लृट् लकारः भवति खलु। ध्रजिष्यति ध्रजिष्यतः
ध्रजिष्यन्ति, ध्रजिष्यसि, ध्रजिष्यथः, ध्रजिष्यथः, ध्रजिष्यामि, ध्रजिष्यावः, ध्रजिष्यामः। लोट् ध्रजतु, ध्रजतात्, ध्रजतां, ध्रजन्तु, ध्रजतात, ध्रजतं, ध्रजत, ध्रजानि, ध्रजाव, ध्रजामः, ध्रजाम। लङ् अध्रजत्, अध्रजताम्, अध्रजन्, अध्रजः, अध्रजतम्, अध्रजत, अध्रजम्, अध्रजाव, अध्रजाम। तदनन्तरं लिङ् ध्रजेत्, ध्रजेतां, ध्रजेयुः, ध्रजेः, ध्रजेतं, ध्रजेत, ध्रजेयं, ध्रजेव, ध्रजेम। आशीलिङ् ध्रज्यात्, ध्रज्यास्तां, ध्रज्यासुः, ध्रज्याः, ध्रज्यास्तं, ध्रज्यास्त, ध्रज्यासं, ध्रज्यास्व, ध्रज्यास्म। सम्यक्। तदनन्तरम् अग्रे भवति लुङ्लकारः। अत्र अतोहरादिर्लघो इत्यस्य प्रवृत्तिः भविष्यति, अतः व्याख्यात्रापि तत्र रूपद्वयमुक्तम् अध्राजीत्, अध्रजीत्। सम्यक्। अतः अध्राजीत्, अध्रजीत्, अध्राजिष्टाम्, अध्रजिष्टाम्, अध्राजिषुः, अध्रजिषुः, अध्राजीः, अध्रजीः, अध्राजिष्टम्, अध्रजिष्टम्, अध्राजिष्ट, अध्रजिष्ट, अध्राजिषम्, अध्रजिषम्, अध्राजिष्व, अध्रजिष्व, अध्राजिष्म, अध्रजिष्म। एवं रूपाणि। लृङि अध्रजिष्यत्, अध्रजिष्यताम्, अध्रजिष्यन्, अध्रजिष्यः, अध्रजिष्यतम्, अध्रजिष्यत, अध्रजिष्यम्, अध्रजिष्याव, अध्रजिष्याम। एवं रूपाणि। सम्यक्। अग्रे तत्र धातुः भवति ध्रजि इति। सम्यक्। इदित्वान्नं भवति, अतः लटि व्याख्याता कथयति अदुपधोयं नाम अकारः उपधायाम् अस्य वर्तते। सम्यक्। अतः इदित्वान्नमि सति ध्रञ्जति, ध्रञ्जतः, ध्रञ्जन्ति, ध्रञ्जसि, ध्रञ्जथः, ध्रञ्जत, ध्रञ्जामि, ध्रञ्जाव, ध्रञ्जाम। सम्यक्। तदनन्तरं लिटः एकं रूपं प्रदत्तं वर्तते व्याख्यात्र दध्रञ्ज कथयति इदित्वान्न लोपो न। दध्रञ्जतु। अत्र टिप्पणीकारः कथयति सम्पादकः संयोगात् परत्वात् कित्वा भावात् इत्युचितम्। किं मूले किमुक्तमस्ति? इदित्वान्न लोपो न, नाम इदित्वान्न लोपः न भवति। एवं खलु? पादटिप्पणीकारणे किमुक्तं? संयोगात् परत्वात् कित्वा भावात्। आम्, कित्वर्गत्वं खलु अपेक्षितं वर्तते। व्याख्यात्र किमुक्तम्? इदित्वान्न लोपो न। इदित्वान्न लोपः इत्यपि वक्तुं शक्यते खलु, क्लेशः नास्ति खलु। ध्रजि इति अस्ति खलु। आम्, संयोगात् परतः कित्वं नास्ति, अतः न, संयोगात् परतः कित्वं यदि स्यात्, संयोगे कारणं किम्? इदित्वं खलु। इदित्वकारणात् संयोगः लब्धः, यतोहि नकारः मध्ये आगतः। तदनन्तरमेव अत्र अनिदितां हरुताय इत्यस्य प्रवृत्तिः न भवति, यतोहि कित्वर्गत्वम् अपेक्षितं, ङित्वर्गत्वं वा अपेक्षितं, तन्न भवति। अतः मूलतः कारणं तु इदित्करणमेव अस्ति खलु। अतः व्याख्यात्रापि यदुक्तं तन्न दोषाय। अस्तु। आम्, तर्हि कथं रूपाणि? दध्रञ्ज, दध्रञ्जतुः, दध्रञ्जुः, दध्रञ्जितः, दध्रञ्जितः, दध्रञ्जथुः, दध्रञ्ज, दध्रञ्ज, दध्रञ्जिव, दध्रञ्जिम। सम्यक्। लुटि ध्रञ्जिता, ध्रञ्जितारौ, ध्रञ्जितारः, ध्रञ्जितासि, ध्रञ्जितास्थः, ध्रञ्जितास्थ, ध्रञ्जितास्मि, ध्रञ्जितास्वः, ध्रञ्जितास्मः। लृट् ध्रञ्जिष्यति, ध्रञ्जिष्यतः, ध्रञ्जिष्यन्ति, ध्रञ्जिष्यसि, ध्रञ्जिष्यथः, ध्रञ्जिष्यथः, ध्रञ्जिष्यामि, ध्रञ्जिष्यावः, ध्रञ्जिष्यामः। लोट् ध्रञ्जतु, ध्रञ्जतात्, ध्रञ्जतां, ध्रञ्जन्तु। ध्रञ्ज, ध्रञ्जतात्, ध्रञ्जतं, ध्रञ्जत, ध्रञ्जानि, ध्रञ्जाव, ध्रञ्जाम। लङ् अध्रञ्जत्, अध्रञ्जताम्, अध्रञ्जन्, अध्रञ्जः, अध्रञ्जतम्, अध्रञ्जत, अध्रञ्जम्, अध्रञ्जाव, अध्रञ्जाम। विध्रिङ् ध्रञ्जेत्, ध्रञ्जेतां, ध्रञ्जेयुः, ध्रञ्जेः, ध्रञ्जेतं, ध्रञ्जेत, ध्रञ्जेयं, ध्रञ्जेव, ध्रञ्जेम। आशीलिङ् ध्रञ्ज्यात्, ध्रञ्जास्तां, ध्रञ्जासुः, ध्रञ्जाः, ध्रञ्जास्तं, ध्रञ्जास्त, ध्रञ्जासं, ध्रञ्जास्व, ध्रञ्जास्म। सम्यक्। लुङि अध्रञ्जीत्, अध्रञ्जिष्टाम्, अध्रञ्जिषुः, अध्रञ्जीः, अध्रञ्जिष्टम्, अध्रञ्जिष्ट, अध्रञ्जिषम्, अध्रञ्जिष्ट,
अध्रञ्जिष्व अध्रञ्जिष्म। अत्रापि नुमः अनन्तरं लघुः न तिष्ठति अकारः संयोगे परगुरुत्वं भवति इति कृत्वा तत्र अतोहलादिर्लघोः इति न भवति। लृङ् अध्रञ्जिष्यत् अध्रञ्जिष्यताम् अध्रञ्जिष्यन् अध्रञ्जिष्यत् अध्रञ्जिष्यः अध्रञ्जिष्यतम् अध्रञ्जिष्यत अध्रञ्जिष्यम् अध्रञ्जिष्याव अध्रञ्जिष्याम। तदनन्तरं अग्रे धातुः व्याख्यातः इङ्गितं करोति। ध्वजीति मूले पश्यन्तु। ध्वज 19-तमः धातुः अस्ति खलु। कथयति ध्वजतीति। ध्वजति इति एकं क्रियापदं मूले अपि प्रदत्तम् अस्ति खलु। अतः कथं रूपाणि ध्वजति ध्वजति ध्वजतः ध्वजन्ति ध्वजसि ध्वजथः ध्वजथ ध्वजामि ध्वजावः ध्वजामः। तदनन्तरं लिटः एकं रूपं व्याख्यात्रा प्रदत्तं वर्तते। दध्वाज नाम तदेव अभ्यासकार्यादिकं सर्वं कृत्वा दध्वाज दध्वजतुः दध्वजुः दध्वजिथ दध्वजथुः दध्वज दध्वाज दध्वाज इति अस्ति खलु। ध्वज इति अस्ति खलु। अतः णलुत्तमो वा इति प्रवृत्तं भविष्यति। दध्वाज दध्वज दध्वजिव दध्वजिम एवं रूपाणि उत्तमपुरुषे च ज्ञेयानि। लुट् ध्वजिता ध्वजितारौ ध्वजितारः ध्वजितासि ध्वजितास्थः ध्वजितास्थ ध्वजितास्मिन् ध्वजितास्वः ध्वजितास्मः। लृट् ध्वजिष्यति ध्वजिष्यतः ध्वजिष्यन्ति ध्वजिष्यसि ध्वजिष्यथः ध्वजिष्यथः ध्वजिष्यामि ध्वजिष्यावः ध्वजिष्यामः। लोट् ध्वजतु ध्वजतात् ध्वजतां ध्वजन्तु ध्वज ध्वजतात् ध्वजतं ध्वजत ध्वजानि ध्वजाव ध्वजाम। लङ् अध्वजत् अध्वजताम् अध्वजन् अध्वजः अध्वजतम् अध्वजत अध्वजम् अध्वजाव अध्वजाम। लिङ् ध्वजेत् ध्वजेतां ध्वजेयुः ध्वजेः ध्वजेतं ध्वजेत ध्वजेयं ध्वजेव ध्वजेम। आशीलिङ् ध्वज्यात् ध्वज्यास्तां ध्वज्यासुः ध्वज्याः ध्वज्यास्तं ध्वज्यास्त ध्वज्यासं ध्वज्यास्व ध्वज्यास्म। अतोहरादिर्लघु इत्यस्य प्रवृत्तिः भविष्यति। अतः रूपद्वयं सर्वत्रापि। लुङि अध्वाजीत् अध्वजीत् अध्वाजिष्टाम् अध्वजिष्टाम् अध्वाजिषुः अध्वजिषुः अध्वाजीः अध्वजीः अध्वाजिष्टम् अध्वजिष्टम् अध्वाजिष्ट अध्वजिष्ट। लुङ् उत्तमपुरुषे अध्वाजिषम् अध्वजिषम् अध्वाजिष्व अध्वजिष्व अध्वाजिष्म अध्वजिष्म एवं रूपाणि भवन्ति। लृङि अध्वजिष्यत् अध्वजिष्यताम् अध्वजिष्यन् अध्वजिष्यः अध्वजिष्यतम् अध्वजिष्यत अध्वजिष्यं मध्यमपुरुषं पुनः वदामि। अध्वजिष्यः अध्वजिष्यतम् अध्वजिष्यत अध्वजिष्यम् अध्वजिष्याव अध्वजिष्याम। सम्यक्। अग्रे व्याख्याता कथयति ध्वञ्जीति मूले ध्वजिगतौ इति अस्ति अग्रे धातुः। सः तत्र इदित् वर्तते। अतः लिटः एकं रूपं व्याख्याता दध्वञ्ज इति कथयति। परन्तु वयं लटः अपि रूपाणि कथयामः। इदित्वान्नुमि ध्वञ्जति ध्वञ्जतः ध्वञ्जन्ति ध्वञ्जसि ध्वञ्जथः ध्वञ्जथ ध्वञ्जामि ध्वञ्जावः ध्वञ्जामः। लिटि दध्वञ्ज दध्वञ्जतुः दध्वञ्जुः दध्वञ्जिथ दध्वञ्जथुः दध्वञ्ज दध्वञ्ज दध्वञ्जिव दध्वञ्जिम एवं रूपाणि। लुटि ध्वञ्जिता ध्वञ्जितारो ध्वञ्जितारः ध्वञ्जितासि ध्वञ्जितास्थः ध्वञ्जितास्थ ध्वञ्जितास्मि ध्वञ्जितास्वः ध्वञ्जितास्मः। लृटि ध्वञ्जिष्यति ध्वञ्जिष्यतः ध्वञ्जिष्यन्ति ध्वञ्जिष्यसि ध्वञ्जिष्यथः ध्वञ्जिष्यथ ध्वञ्जिष्यामि ध्वञ्जिष्यावः ध्वञ्जिष्यामः। लोटि ध्वञ्जतु ध्वञ्जतात् ध्वञ्जतां ध्वञ्जन्तु ध्वञ्ज ध्वञ्जत ध्वञ्ज ध्वञ्जतात् ध्वञ्जतं ध्वञ्जत ध्वञ्जानि ध्वञ्जाव ध्वञ्जाम। लङि अध्वञ्जत् अध्वञ्जताम् अध्वञ्जन् अध्वञ्जः अध्वञ्जतम् अध्वञ्जत अध्वञ्जम् अध्वञ्जाव अध्वञ्जाम। तदनन्तरं लिङि ध्वञ्जेत् ध्वञ्जेतां ध्वञ्जेयुः ध्वञ्जेः ध्वञ्जेतं ध्वञ्जेत ध्वञ्जेयं ध्वञ्जेव ध्वञ्जेम। आशीर्लिङि ध्वञ्जात् ध्वञ्जास्तां ध्वञ्जासु ध्वञ्जाः ध्वञ्जास्तं ध्वञ्जास्त ध्वञ्जासं ध्वञ्जास्व ध्वञ्जास्म। लुङि अध्वञ्जीत् अध्वञ्जिष्टाम् अध्वञ्जिषुः अध्वञ्जीः अध्वञ्जिष्टम् अध्वञ्जिष्ट अध्वञ्जिषम् अध्वञ्जिष्व अध्वञ्जिष्म। आशीर्लिङि अध्वञ्जिष्यत् अध्वञ्जिष्यताम् अध्वञ्जिष्यन्
अध्वञ्जिष्यः अध्वञ्जिष्यतम् अध्वञ्जिष्यत अध्वञ्जिष्यम् अध्वञ्जिष्याव अध्वञ्जिष्याम सम्यक् इति एते केचन गत्यर्थकाः अत्र पठिताः। एतेषाम् एकमेकं लटः रूपं मूले प्रदत्तमित्युक्तमेव। अग्रे इदानीम् अग्रिमं धातुं पश्यामः। अग्रे धातुः वर्तते कूज अव्यक्ते शब्दे 23-200तमः धातुः इति। कूज इति अत्र तदेव अव्यक्तशब्दार्थे यद्यपि पूर्वमपि धातवः अस्माभिः पठिताः, परन्तु तत्र अव्यक्तशब्देषु अपि वैविध्यं भवति। कोकिलः यथा अव्यक्तं शब्दं करोति तादृश अर्थे अयं धातुः प्रयुज्यते। समीचीनम्। आं तर्हि तत्र व्याख्याता कथयति कूज अव्यक्ते शब्दे स्पष्टं नाम स्पष्टं वर्तते, तत्र किमपि वक्तव्यम् इति नास्ति। अयम् अदित् धातुः वर्तते। कूज नाम जकारान्तः वस्तुतः एषः वर्तते, अकारस्य इतसंज्ञत्वात् लोपः भवति। आं तर्हि प्रकृते कथं रूपाणि इति चेत् लटि कूजति कूजतः कूजन्ति, कूजसि कूजथः कूजथ कूजामि कूजावः कूजामः। लिटि तदेव कूज कूज कुकूज कुकूज कुहोश्चु चुकूज चुकूज इति रूपं भविष्यति। चुकूज चुकूजतुः चुकूजुः चुकूजितः चुकूजथुः चुकूज चुकूज चुकूजिव चुकूजिम एवं रूपाणि अत्र ज्ञेयानि। लुटि कूजिता कूजितारो कूजितारः कूजितासि कूजितास्थः कूजितास्थः कूजितास्मि कूजितास्वः कूजितास्मः। अग्रे लृट् कूजिष्यति कूजिष्यतः कूजिष्यन्ति कूजिष्यसि कूजिष्यथः कूजिष्यथः कूजिष्यामि कूजिष्यावः कूजिष्यामः। लोट् कूजति कूजतु कूजतात् कूजतां कूजन्तु कूज कूजतात् कूजतं कूजत कूजानि कूजाव कूजाम। लङ् अकूजत् अकूजताम् अकूजन् अकूजः अकूजतम् अकूजत अकूजम् अकूजाव अकूजाम। लिङ् कूजेत् कूजेतां कूजेयुः कूजेयः कूजेतं कूजेत कूजेयं कूजेव कूजेम। आशीर्लिङ् कूज्यात् कूज्यास्तां कूज्यासुः कूज्याः कूज्यास्तं कूज्यास्त कूज्यासं कूज्यास्व कूज्यास्म। लुङ् अकूजित् अकूजिष्ठाम् अकूजिषुः अकूजिः अकूजिष्ठम् अकूजिष्ट अकूजिषम् अकूजिष्व अकूजिष्म। तदनन्तरं लृङ् लृङ् लकारः अकूजिष्यत् अकूजिष्यताम् अकूजिष्यन् अकूजिष्यः अकूजिष्यतम् अकूजिष्यत अकूजिष्यम् अकूजिष्याव अकूजिष्याम। सम्यक्। ततः अग्रे भवति व्याख्याता कथयति सर्जतीत्यत्र शोपदेशत्वात् सत्वं। मूले अग्रे धातुद्वयमस्ति अर्जषर्ज अर्जने। अर्जनार्थे एतद्धातुद्वयं भवति। कूज धातोः चुकूज इति लिटः मूले प्रदत्तं वर्तते। तानि च रूपाणि अस्माभिः उक्तानि तत्सम्बन्धीनि। आम् अर्जधातोः एकं रूपं दत्तमस्ति अर्जति मूले, लिटः रूपम् आनर्ज इति। एवं खलु। अतः अस्य रूपाणि आदौ वयं वदामः। अर्जति अर्जतः अर्जन्ति अर्जसि अर्जथः अर्जथः अर्जामि अर्जावः अर्जामः। लिटि नुडागमः विशेषः वर्तते। नाम अर्ज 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 अत आदेः आ अर्ज नुडागमः आन् अर्ज आनर्ज। सम्यक्। आनर्ज आनर्जतु आनर्जुः आनर्जितः आनर्जथुः आनर्ज आनर्ज आनर्जिव आनर्जिम एवं लिटिरूपाणि। लटि अर्जिता अर्जितारो अर्जितारः अर्जितासि अर्जितास्थः अर्जितास्थ अर्जितास्मि अर्जितास्वः अर्जितास्मः। लृटि अर्जिष्यति अर्जिष्यतः अर्जिष्यन्ति अर्जिष्यसि अर्जिष्यथः अर्जिष्यथः अर्जिष्यामि अर्जिष्यावः अर्जिष्यामः। लोटि अर्जतु अर्जतात् अर्जताम् अर्जन्तु अर्जतात् अर्जतम् अर्जतः अर्जानि अर्जाव अर्जाम।
लङि आडागमः विशेषः वर्तते आडजादीनाम् इत्यनेन। अतः आर्जत् आर्जताम् आर्जन् आर्जः आर्जतम् आर्जत आर्जम् आर्जाव आर्जाम लङि विधिलिङि अर्जेत अर्जेताम् अर्जेयुः अर्जेः अर्जेतम् अर्जेत अर्जेयम् अर्जेव अर्जेम। आशीर्लिङि अर्जात् अर्जास्ताम् अर्जासु अर्जाः अर्जास्तम् अर्जास्त अर्जासम् अर्जास्व अर्जास्म। तदनन्तरं लुङि अत्रापि आडागमः आर्जीत् आर्जिष्ठाम् आर्जिषुः आर्जीः आर्जिष्ठम् आर्जिष्ठ आर्जिषम् आर्जिषम् आर्जिष्ट आर्जिषम् आर्जिष्व आर्जिष्म। लृङि अत्रापि आडागमः आर्जिष्यत् आर्जिष्यताम् आर्जिष्यन् आर्जिष्यः आर्जिष्यतम् आर्जिष्यत आर्जिष्यम् आर्जिष्याव आर्जिष्याम। सम्यक्। इदानीं सर्जधातोः विषये तदेव व्याख्यात्रा तत्र उक्तमेव सर्जति इत्यत्र शोपदेशत्वान् शोपदेशत्वात् सत्वं नाम सत्वं भवति इति भावः। सम्यक्। तर्हि अत्र मूले रूपद्वयम् अस्यापि दत्तमस्ति खलु सर्ज ससर्ज एवं रीत्या सर्जति ससर्ज एवं खलु। अतः तत्र अर्जनार्थकस्य अस्य धातोः लटि रूपं वदामः, रूपाणि वदामः। सर्जति सर्जतः सर्जन्ति सर्जसि सर्जथः सर्जथः सर्जामि सर्जावः सर्जामः। लिटि ससर्ज ससर्जतुः ससर्जुः ससर्जितः ससर्जथुः ससर्ज ससर्ज ससर्जिव ससर्जिम। लुङि सर्जिता सर्जितारो सर्जितारः सर्जितासि सर्जितास्थः सर्जितास्थः सर्जितास्म सर्जितास्व सर्जितास्मः। लृट् सर्जिष्यति सर्जिष्यतः सर्जिष्यन्ति सर्जिष्यसि सर्जिष्यथः सर्जिष्यथः सर्जिष्यामि सर्जिष्यावः सर्जिष्यामः। तदनन्तरं लोट् भवति अग्रे सर्जतु सर्जतात् सर्जतां सर्जन्तु सर्ज सर्जतात् सर्जत्तं सर्जत सर्जानि सर्जाव सर्जाम। लङ् असर्जत् असर्जताम् असर्जन् असर्जः असर्जतम् असर्जत असर्जम् असर्जाव असर्जाम। लिङ् सर्जेत् सर्जेतां सर्जेयुः सर्जेः सर्जेतं सर्जेत सर्जेयं सर्जेव सर्जेम। तदनन्तरम् अग्रे भवति आशीर्लिङ्लकारः सर्जात् सर्जास्तां सर्जासुः सर्जाः सर्जास्तं सर्जास्त सर्जासं सर्जास्व सर्जास्म। तदनन्तरं लिङ् एवम् असर्जीत् असर्जिष्ठाम् असर्जिषु असर्जीः असर्जिष्ठम् असर्जिष्ट असर्जिषम् असर्जिष्व असर्जिष्म। लृङ् असर्जिष्यत् असर्जिष्यताम् असर्जिष्यन् असर्जिष्यः असर्जिष्यतम् असर्जिष्यत असर्जिष्यम् असर्जिष्याव असर्जिष्याम इति अत्र च रूपाणि भवन्ति। सम्यक्। ततः अग्रे धातुः भवति मूले तत्र गर्जष धातुः दृश्यते शब्दे गर्जशब्दे सिंहः गर्जति खलु तस्मिन् अर्थे। व्याख्याता अस्मिन् विषये किमपि नोक्तम् अतः वयम् अस्य रूपाणि वदामः। व्याख्याता तु अजधातोः विषये कथयन्नस्ति। स तु धातुः किञ्चित् अग्रे आगमिष्यति तत्र विशेषाः सन्ति। ततः पूर्वम् एते धातवः अस्माभिः वक्तव्याः गर्जशब्दे। आम् तर्हि लट् गर्जति गर्जतः गर्जन्ति गर्जसि गर्जथः गर्जथः गर्जामि गर्जावः गर्जामः। लिट् जगर्ज जगर्जतुः जगर्जुः जगर्जिथ जगर्जथुः जगर्ज जगर्ज जगर्जिव जगर्जिम। लोट् गर्जिता गर्जितारो गर्जितारः गर्जितासि गर्जितास्थः गर्जितास्थः गर्जितास्मि गर्जितास्वः गर्जितास्मः। लृट् गर्जिष्यति गर्जिष्यतः गर्जिष्यन्ति गर्जिष्यसि गर्जिष्यथः गर्जिष्यथः गर्जिष्यामि गर्जिष्यावः गर्जिष्यामः। लोट् गर्जतु गर्जतात् गर्जतां गर्जन्तु गर्ज गर्जतात् गर्जतं गर्जत गर्जानि गर्जाव गर्जाम। लङ् अगर्जत् अगर्जताम् अगर्जन् अगर्जः अगर्जतम् अगर्जत अगर्जम् अगर्जाव अगर्जाम। लिङ् गर्जेत गर्जेतां गर्जेयुः गर्जेः गर्जेतं गर्जेत गर्जेयं गर्जेव गर्जेम। तदनन्तरम् आशीर्लिङ् गर्जात् गर्जास्तां गर्जासु गर्जाः गर्जास्तं गर्जास्थ गर्जासं गर्जास्व गर्जास्म। तदनन्तरं
लुङ् लकारः अगर्जीत अगर्जिष्ठाम् अगर्जिषुः अगर्जीः अगर्जिष्टम् अगर्जिष्ठ अगर्जिषम् अगर्जिष्व अगर्जिष्मा ततः लृङ् लकारः अगर्जिष्यत् अगर्जिष्यताम् अगर्जिष्यन् अगर्जिष्यः अगर्जिष्यतम् अगर्जिष्यत अगर्जिष्यम् अगर्जिष्याव अगर्जिष्याम एवं लृङि च रूपाणि भवन्ति। सम्यक्। तदनन्तरम् अग्रे मूले धातुपाठे रूपम् अस्ति तर्जभर्त्सने। सम्यक्। अतः तर्जयति तर्जयामि इति वदामः खलु, तदर्थं तु अयं धातुः चुरादौ वा दिवादौ वा अस्ति इति अग्रे द्रक्ष्यामः। भ्वादौ तु अस्ति, अतः तस्य रूपद्वयं मूले प्रदत्तं वर्तते। किं? तर्जति तदर्जा, एवं खलु। तर्हि कथं लटि? तर्जति तर्जतः तर्जन्ति तर्जसि तर्जथः तर्जथः तर्जामि तर्जावः तर्जामः। लिटि ततर्ज ततर्जतुः ततर्जुः तदर्जितः तदर्जथुः तदर्जथुः तदर्ज ततर्ज ततर्जिव ततर्जिम। लटि तर्जिता तर्जितारौ तर्जितारः तर्जितासि तर्जितास्थः तर्जितास्थ तर्जितास्मि तर्जितास्वः तर्जितास्मः। लृटि तर्जिष्यति तर्जिष्यतः तर्जिष्यन्ति तर्जिष्यसि तर्जिष्यथः तर्जिष्यथः तर्जिष्यामि तर्जिष्यावः तर्जिष्यामः। लोटि तर्जतु तर्जतात् तर्जतां तर्जन्तु तर्जतर्जतात् तर्जतं तर्जत तर्जानि तर्जाव तर्जामा। लङि अतर्जत् अतर्जताम् अतर्जन् अतर्जः अतर्जतम् अतर्जत अतर्जम् अतर्जाव अतर्जामा। ततः विधिलिङि तर्जेत् तर्जेतां तर्जेयुः तर्जेः तर्जेतं तर्जेत तर्जेयं तर्जेव तर्जेम। ततः आशीर्लिङि तर्जा तर्जास्तां तर्जासुः तर्जाः तर्जास्तं तर्जास्तः तर्जासं तर्जास्व तर्जास्म। तदनन्तरं तत्र आशीर्लिङ्गः अनन्तरं लुङ् लुङ् भवति खलु। तर्हि तत्र कथं रूपाणि? अतर्जित अतर्जिष्ठाम् अतर्जिषुः अतर्जिः अतर्जिष्टम् अतर्जिष्ठ अतर्जिषम् अतर्जिष्व अतर्जिष्म। लृङि अतर्जिष्यत् अतर्जिष्यताम् अतर्जिष्यन् अतर्जिष्यः अतर्जिष्यतम् अतर्जिष्यत अतर्जिष्यम् अतर्जिष्याव अतर्जिष्याम। एवं रूपाणि। सम्यक्। अग्रे भवति कर्ज व्यथने इति अस्ति। नाम व्यथा कश्चन दुःखविशेषः, कष्टदः अन्तः यः भवति तस्मिन् विषये अयं कर्ज इति धातुः वर्तते। तस्य लटि रूपाणि कथं भवन्ति इति चेत् कर्जति कर्जतः कर्जन्ति कर्जसि कर्जथः कर्जथः कर्जामि कर्जावः कर्जामः। तदनन्तरं अग्रे लिट् भवति। चकर्ज चकर्जतुः चकर्जुः चकर्जितः चकर्जथुः चकर्ज चकर्ज चकर्जीव चकर्जिम। ततः लुट् कर्जिता कर्जितारो कर्जितारः कर्जितासि कर्जितास्थः कर्जितास्थः कर्जितास्मि कर्जितास्वः कर्जितास्मः। ततः लृट् कर्जिष्यति कर्जिष्यतः कर्जिष्यन्ति कर्जिष्यसि कर्जिष्यतः कर्जिष्यथः कर्जिष्यामि कर्जिष्यावः कर्जिष्यामः। ततः लोट् कर्जतु कर्जतात् कर्जतां कर्जन्तु कर्ज कर्जतात् कर्जतं कर्जत कर्जानि कर्जाव कर्जामः। कर्जाम कर्जानि कर्जाव कर्जाम। अग्रे अकर्जत् नाम लुङ् लकारः अकर्जत् अकर्जताम् अकर्जन् अकर्जः अकर्जतम् अकर्जत अकर्जम् अकर्जाव अकर्जाम। सम्यक्। तदनन्तरं लिङ् कर्जेत् कर्जेतां कर्जेयुः कर्जेः कर्जेतं कर्जेत कर्जेयं कर्जेव कर्जेम। ततः आशीर्लिङ् कर्जात् कर्जास्तां कर्जासुः कर्जाः कर्जास्तं कर्जास्त कर्जासं कर्जास्व कर्जास्म। तदनन्तरं लुङ् अकर्जीत् अकर्जिष्ठाम् अकर्जिषुः अकर्जीः अकर्जिष्ठम् अकर्जिष्ट अकर्जिषम् अकर्जिष्व अकर्जिष्म। ततः लृङ् अकर्जिष्यत् अकर्जिष्यताम् अकर्जिष्यन् अकर्जिष्यः अकर्जिष्यतम् अकर्जिष्यत अकर्जिष्यम् अकर्जिष्याव अकर्जिष्याम। सम्यक्। एवम् अस्य रूपाणि वक्तव्यानि। अग्रे
आं कर्जधातोः अनन्तरं खर्जपूजने च इति अस्ति अग्रिमः धातुः। नाम अयं धातुः व्यथनार्थे अपि वर्तते, पूजनार्थे अपि वर्तते। कः? खर्जति इति। अतः तत्र लटि कथं रूपाणि भवन्ति इति चेत् तदेव आम् खर्जति खर्जतः खर्जन्ति, खर्जसि खर्जथः खर्जतः, खर्जामि खर्जावः खर्जामः। सम्यक्। ततः चखर्ज चखर्जतुः चखर्जुः, चखर्ज चखर्जथुः चखर्ज, चखर्ज चखर्जिव चखर्जिम। सम्यक्। तदनन्तरं लुट्लकारः एवं खर्जिता खर्जितारो खर्जितारः, खर्जितासि खर्जितास्थः खर्जितास्थः, खर्जितास्मि खर्जितास्वः खर्जितास्मः। ततः लृट् खर्जिष्यति खर्जिष्यतः खर्जिष्यन्ति, खर्जिष्यसि खर्जिष्यथः खर्जिष्यथः, खर्जिष्यामि खर्जिष्यावः खर्जिष्यामः। ततः लोट् खर्जतु खर्जतात् खर्जतां खर्जन्तु, खर्ज खर्जतात् खर्जतं खर्ज खर्जतात् खर्जतं खर्जत। एवं खलु? खर्जानि खर्जाव खर्जाम। ततः लङ् अखर्जत् अखर्जताम् अखर्जन् अखर्जः अखर्जतम् अखर्जत, अखर्जम् अखर्जाव अखर्जाम। ततः लिङ् खर्जेत् खर्जेतां खर्जेयुः खर्जेः खर्जेतं खर्जेत, खर्जेयं खर्जेव खर्जेम। आशीर्लिङ् खर्ज्यात् खर्जास्तां खर्जासुः खर्जाः खर्जास्तां खर्जास्त, खर्जाः खर्जास्तं खर्जास्त, खर्जासं खर्जास्व खर्जास्म। एवं पूजनार्थकः एषः अपि धातुः सिद्धः भवति। अत्र च मूले चखर्ज इति रूपं पठितं वर्तते एकमेव। सम्यक्। इतः अग्रे धातुं पश्यामः। कः धातुः अस्ति चेत् अजगतिक्षेपणयोः इति अस्ति। व्याख्याता कथयति अजगतीति। नाम अयम् अजधातुः गत्यर्थकः क्षेपणार्थकश्च। अजति इति एकं रूपं मूले प्रदत्तं वर्तते। व्याख्याता अपि कथयति लिटि लटि अजति इत्यादि सिद्धवत् कृत्य लिटिविशेषमाः नाम लिटिविशेषाय सूत्रमग्रे कथयिष्यते। ततः पूर्वं लटः रूपाणि वयम् अत्र वदामः। तर्हि अत्र अजति अजतः अजन्ति, अजसि अजथः अजथ, अजामि अजावः अजामः। एवं लटि भवन्ति अत्र रूपाणि। समीचीनम्। अधुना अग्रे अत्र सूत्रं पठ्यते। नाम लिटि कश्चन विशेषः वर्तते। तदर्थं व्याख्याता कथयति सिद्धवत् कृत्य लिटिविशेषणाः अजेर्व्यघञपोः। नाम सूत्रमस्ति मूले अजेर्व्यघञपोः। व्याख्यायां घञयोः इति जातं वर्तते। वस्तुतः घञपोः इति कर्तव्यं। तत्र पकारः अस्ति सः अजेर्व्यघञपोः इति। तत्र सूत्रे द्वे पदे भवतः अजेः इति एकं, घञपोः इति चापरम्। अजेः इति तत्र षष्ठी विभक्तिः भवति। नैव त्रीणि पदानि सन्ति। अजेः इति एकं षष्ठ्यन्तं, वि इति द्वितीयं पदं भवति। तद्विषये व्याख्याता कथयति इति दीर्घान्तं लुप्तप्रथमाकं। नाम दीर्घः नाम अत्र वि इत्यत्र दीर्घः वर्तते। नाम दीर्घ ईकारान्तः अयं शब्दः। तस्य च प्रथमा विभक्त्यन्तम् इदं रूपं भवति वि इति, परन्तु प्रथमा तत्र लुप्ता वर्तते इति। लुप्तप्रथमाकम् इदं वर्तते इति भावः। एतादृशी विभक्तिलोपव्यवस्था च अस्माभिः असकृतपूर्वं दृष्टैव अस्ति, पठितैव अस्ति। एवं खलु? घञपोः घञ्च अप्च घञपौ तयोः घञपोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। सम्यक्।
व्याख्याता कथयति आर्थधातुके इति अधिकृतम् आर्थधातुके इति अधिकारः अत्र आयाति इति। सम्यक्। ततः विषयसप्तम्येषा न तु परसप्तमी। ओह्, नाम घञपोः इत्यत्र सप्तमी विभक्तेः द्विवचनम् अस्ति इत्युक्तं किल। सा एषा सप्तमी विषयसप्तमी भवति इति। कुतः कथमुच्यते? व्याख्यानात्। व्याख्यानञ्च लक्ष्यं पुरस्कृत्य क्रियते। कथयति तदाह आर्थधातुकविषय इत्यादिना मूले अवलोक्यताम्। न न न न न आर्धधातुके इत्यत्र या सप्तमी सा विषयसप्तमी। घञपोः इति तु विषयसप्तमी न। अपि च घञपोः इति नास्ति पदं तृतीयं पदं। तृतीयं पदं किमस्ति? अघञपोः इति। अत एव वि अघञपोः अत्र यण खलु भवति। अतः व्यघञपोः इति भवति। एवं खलु। अतः प्रकृते तदेव। नाम तत्र नञ् तत्पुरुषः अपि कर्तव्यः। नाम आदौ इतरेतरयोगद्वन्द्वः क्रियते खलु। घञ् च अप् च घञपौ न घञपौ अघञपौ तयोः अघञपोः। एवं नञ् तत्पुरुषसमासः नाम इतरेतरयोगद्वन्द्वगर्भनञ् तत्पुरुषसमासः अघञपोः इति पदे वर्तते इति भावः। सम्यक्। इदानीं सूत्रार्थं पश्यामः। अजेः वी स्यात्। अजेः वि इत्ययमादेशः स्यात्। वि इति आदेशः भवति कस्य? अज इति धातोः स्थाने। आर्थधातुकविषये आर्धधातुकविषये गम्यमाने घञमपं च वर्जयित्वा घञम् अपं च वर्जयित्वा इति। अग्रे कथयति व्याख्याता अजेरिति इकानिर्देशः। एवं खलु सूत्रे अजेः। यद्यपि धातुरयम् अदित् नाम अकारः इति यस्य, तथापि इकानिर्देशः अत्र कृतः वर्तते। कथयति अजधातोः इत्यर्थः। कथयति आर्धधातुके इति परसप्तम्याश्रयणेन तु वेवीयते इति न स्यात्। यङ्लुकि भवति खलु प्रयोगः। कः? वेवीयते। तत्र अजत् इति धातोः स्थाने वि इति आदेशः क्रियते। अतः तत्र यङ् उत्पद्यते। यङि परतः द्वित्वं भवति। विवीय अभ्यासस्य गुणः भवति। वेवीय ततः लटितपि शपि वेवीयते। लटि तप्रत्ययः भवति। कथयति नाम परसप्तम्याश्रयेण यदि आर्धधातुके नाम आर्धधातुके संज्ञके परतः इत्येवं परसप्तमी आश्रिता स्यात् तर्हि तु वेवीयते इति यङन्तः प्रयोगः। यतः पठति पठ्यते खलु इत्यादीनि यङन्तरूपाणि भवन्ति खलु। तद्वत् वेवीयते इति न स्यात्। कुतः? कथयति वीभावात् प्राक् अजादित्वात् ञासम्भवात् इति। सम्यक्। नाम यावत्पर्यन्तं वि इति आदेशः न स्यात् तावत्पर्यन्तं यङ् प्रत्ययः न स्यादेव। एतदर्थं नाम अस्याः पङ्क्तेः अवगमनाय अत्र अस्माभिः नाम यङ् प्रत्ययविधायकं सूत्रं किञ्चिदत्र अवगन्तव्यं। यङ् प्रत्ययविधायकं सूत्रं किं भवति इति चेत्
धातोः कर्मणः समानकर्तृकादिच्छ नैव नैव न तत्तु सन्विधायकं भवति। धातोरेकाचो हलादेः क्रियासंविहारे यङ् इति भवति। सम्यक्। अतः तत्र हलादिः भवति यः धातुः तस्मादेव यङ् भवति क्रियासमविहारार्थे। क्रियासंविहारः नाम किं भवति इति भृषत्वम् अथवा पौनःपुन्यम् इति सर्वं वयम् अग्रे पठिष्यामः। सद्यः यङ् प्रत्ययार्थं धातुः हलादिरेव अपेक्षितः इति अवगमनमस्ति चेत् पर्याप्तमस्ति अस्याः पङ्क्तेः अवगमनाय। अधुना पश्यन्तु किमुक्तं। वीभावात् प्राग् अजादित्वात् ञसम्भवात् नाम ञः असम्भवः ञसम्भवः नाम यावत्पर्यन्तं वि इति आदेशः न स्यात् तावत्पर्यन्तं तत्र अजधातोः यङ् प्रत्ययः न सम्भवति। कुतः? यतोहि हलन्तस्य हलादेरेव यङ् प्रत्ययः उक्तः वर्तते। अजधातुस्तु अजादिः वर्तते, हलादिर्नास्ति खलु। सम्यक्। अतः तत्र यङ् न प्रवर्तेत। सम्यक्। अजधातोः परतः आर्धधातुकसंज्ञकः यङ् न सुतरां भवितुम् अर्हति। कुतः? यतोहि अजधातुः तु अजादिः वर्तते। अतः तत्र आर्धधातुके इत्यत्र विषयसप्तमी इति नोच्यते। क्षन्तव्यः, परसप्तमी इति नोच्यते। नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति अस्य विषयस्य इत्येतस्य विषयः नास्ति सः। एवं खलु? परन्तु आर्धधातुके विवक्षिते नाम आर्धधातुकं यदा विवक्षितं भवति नाम करिष्यते कः यङ् इति प्रत्ययः विधास्यते तस्य विवक्षायां सत्यामेव अजधातोः वि इति आदेशः भवतु। अतः इदानीं नाम अज इत्यस्य स्थाने वि इति आदेशः जातः तर्हि यङ् प्रत्ययः भवति। नाम अजादित्वं धातोः लभ्यते ततः साक्षात् यङ् तत्र परतः आगत्य तिष्ठति। यदि परसप्तमी इति स्वीक्रियेत तर्हि अज इति धातोः कदापि यङ् नोत्पद्यते। कुतः? यतोहि सः हलादिर्नास्ति। तदेव उक्तम् अजादित्वात् ञसम्भवात् नाम अजादिः एषः धातुः वर्तते। अतः यङः असम्भवः स्यात्। अतः अत्र विषयसप्तमी एव आश्रयणीया। तदेव कथयति अग्रे। विषयसप्तम्याश्रयणेन तु ञङि विवक्षिते विभावे सति हलादित्वात् ञङ् निर्बाधः न यङि विवक्षिते तत्र विभावः भवत्येव। अधुना अस्य हलादित्वं सम्पद्यते। अधुना यङ् भवितुम् अर्हति। यङः विधाने तत्र बाध एव न भवति इति भावः। अतः विषयसप्तम्या एषः अर्थः तत्र आश्रीयते। कः? नाम आर्धधातुकविषये घञमपञ्च वर्जयित्वा इति एवमस्ति। सम्यक्। घञ् अप् इत्यपि आर्धधातुकमेव वर्तते प्रत्ययद्वयं। परन्तु तयोः विवक्षायां सत्यां तयोः विषये गम्यमाने अपि तत्र अजेः वि इति आदेशो न भवति। तच्च दलकृत्यम् अथवा दलप्रयोजनम् अग्रे उच्यमानम् अस्ति। अधुना किं कथ्यते? आम् अघञपोः किम् इति घञ् समाजः। अत्र घञ् प्रत्ययः विधीयते। सम्यक्। सम उपसर्गपूर्वक अजधातोः घञ् प्रत्ययः विधीयते। सम् अज् आ ञत्वात् उपधः वृद्धिः भवति। सम् आज समाज सुप्रत्ययः सस्य रुत्वे विसर्गस्य समाजः इति उच्यते। यदि अत्र अयं निषेधः नोच्येत तर्हि प्रकृते अपि वि इति आदेशः स्यात्। तर्हि सं वि यण संव्यः इति किमपि अनिष्टं रूपं भवति स्म।
अतः घञः विषयं वर्जयित्वैव एषः वि इति आदेशः अजधातोः स्थाने भवति इति भावः। अग्रे कथयति समुपदो रजः पशुषु इति समजः। भावे घञ् भवति समाजः इत्यत्र, परन्तु समजः इति अपः उदाहरणं वर्तते। कथयति इत्यपि, नाम इति अपि इत्युच्यते तत्र, नाम अपप्रत्यये परतः, एवं खलु। इति अपि नाम अपप्रत्यये परतः एवं भवति इति भावः। सम्यक्। तर्हि तत्र नाम सम उपसर्गपूर्वकः अज् इति धातुः भवति। तस्माच्च अज् इति धातोः तत्र अप् इति प्रत्ययः भवति। सम् अज् अपः अवशिष्यते। अप् ङित् नास्ति, णित् नास्ति, अतः अत्र वृद्धिप्रसङ्गोऽपि नास्ति। अतः सम् अज् समज, ततः सुप्रत्ययः सस्य रूपविसर्गे सति समजः इति रूपं सिद्धं भवति। अत्रापि तत्र वि इति आदेशो न भवति। तदेव कथयति अग्रे, अत्र अघञपोः न अग्रे भिन्नः विषयः। तर्हि नाम एतत् सम्बद्धः एव अग्रे विषयः, परन्तु प्रत्युदाहरणविचारः एतावता अत्र कृतः भवति। समजः नाम अत्रापि वि इति आदेशः स्यात्, अघञपोः इति निषेधः इति न स्यात्। तर्हि सं वि नाम अप्रत्ययस्य अ इति अवशिष्टः स्यात्, यण स्यात्, संव्यः इति किमपि अनिष्टं रूपं स्यात्, यत्तु नापेक्षितं। समजः इति पशोः अर्थे अपेक्षितं, समाजः इति मानवानां समूहविशेषार्थे अपेक्षितं भवति रूपम्। अतः अत्र वि इति आदेशः न भवति इति अघञपोः इत्यस्य कथनस्य अभिप्रायः। अग्रे कश्चन विशेषः उच्यते। किम्? अत्र अघञपोः न वक्तव्यं, व्याख्यात्र उच्यमानं वर्तते, मूले यद्यपि नास्ति। अत्र अघञपोः इति न वक्तव्यम्, एवं खलु। कुतः? वालिटि इत्यतः वा इत्यनुवर्तते। व्यवस्थितविभाषेयं, व्यवस्थितविभाषाविषये अस्माभिः असकृतपूर्वं पठितमस्ति। अवङ्स्फोटायनस्य इत्यादितः आरभ्य कथयति घञ् अपि च न भवति इति अर्थः व्यवस्थितविभाषया ग्राह्यः इति। ल्युटि वलादावार्धधातुके च विकल्पः इति। ल्युटि परतः वलादिः, ल्युटि वलादौ आर्धधातु केचन, नाम ल्युटि परतः वलादिः आर्धधातुकसंज्ञकः च यदा परतः भवति तदा विकल्पः कस्य? अस्य वि इति आदेशस्य। कथयति अन्यत्र तु आर्धधातुके नित्यम् इति भाष्यकैयटयोः स्थितं, तदाह वलादावार्धधातुके वेश्यते। वलादिः आर्धधातुकसंज्ञकः यदा परतः तत्र विकल्पेन भवति अयम् आदेशः इति। परन्तु विकल्पपरतया यद् उदाहरणं तत् क्व उक्तं मूले? एकक्षणम् आम्, अत्र इतः अग्रे केचन गूढः विचाराः वर्तन्ते। आम् तत्र इतः अग्रे यदि मोतिलाल् बनारसीदास् इति प्रकाशनं भवताम् अस्ति तर्हि 1700 पृष्ठे पश्यन्तु। तत्र रूपद्वयम् अस्ति, विवयिथ विवेथ इति आजिथ इत्यपि वर्तते। अतः वलादावार्धधातुके परतः विकल्पेन भवति अयं वि इति आदेशः। अस्य आरम्भः इतः एव कृतवान्। कुतः? व्याख्याता। कुतः? अत्र अघञपोः इति न वक्तव्यम्, एवं खलु। अयं इति अनुक्त्वा, नाम एतद् अनुक्त्वा अत्र न उक्त्वा वालिटि इत्यादिविचारः कर्तव्यः। सम्यक्। इतः अग्रे पुनः पठिष्यामः। कुतः? अत्र अघञपोः इति न वक्तव्यम् इति यदुक्तं खलु।
यत्र बहवः विशेषाः महान्तः विशेषाः अग्रे आरब्धाः भवन्ति एतान् अग्रिमे पाठे एव पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च बुहादिप्रकरणस्यास्य अस्माकं क्रमे सप्तसप्ततितमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।